प्रत्यवरुद्ध भोजनः कथं प्रवेत्तः किमकारषेत्ततः। सूत उवाच वंशं कुरोर्वंशदवाग्निर्हृतं संरोहयेत्वा भवभावनो हरिः निवेशयित्वा निजराज्यैश्वरो युधिष्ठिरं प्रीतमना बभूवः निशम्य भीष्मोक्तमथाच्युतोक्तं प्रवृत्तविज्ञानविधूतविभ्रमः शशास गामिन्द्रैवाजितश्रियः शशास गामिन्द्रैवाजितश्रयः परिध्युपां तामनुजानुवर्तितः कामं ववर्ष पर्जन्यः सर्वकामदुघामहि शिशिशुस्म व्रजान् गावः पयसोधस्वतिर्मुदा नद्यः समुद्रा गिरयः स वनस्पतिविरुधः फलन्त्योषधयः सर्वाः काममन्वृतु तस्य वै नाधयो व्याधयः क्लेशादैव भूतात्महेतवः अजातशत्राव भवन् जन्तूनां राज्ञि कर्हिचित् उषित्वास्तिनपुरे मासान् कतिपयान् हरिः सुहृदां च विशोकाय स्वसुष्य प्रियकाम्यया आमन्त्र्य चाभ्यनुज्ञातः परिष्वद्याभिवाद्यतम् आरुरोह रथं कैश्चित् परिष्वक्तोऽभिवादितः सुभद्रा द्रौपदी कुन्ती विराट तनया तथा गान्धारी धृतराष्ट्रश्च युत्सुर्गौतमो यमौ वृकोदरश्च धौम्यश्च स्त्रियो मत्स्य सुदादयः न सेहिरे विमुह्यन्तो विरहं शार्ङ्गधन्वनः सत्सङ्गान् मुक्तदुस्सङ्गो हातुं नोत्सहते बुध कीर्त्यमानं यशो यस्य सकृदा कर्ण्यरोचनं तस्मिन्यस्तधियः पार्थ सहेरन् विरहं कथं दर्शनस्पर्शसंलापशयनासन भोजनैः सर्वे ते निमिषैरक्षैस्तमनुद्धृतचेतसः वीक्षन्तः स्नेहसम्बद्धा विचेलुस्तत्र तत्र निरुन्धन्नुद्गलद्बाष्पम् औत्कण्ठ्याद्देवकी सुते निर्यात्यगारान्नो भद्रम् इति स्यात् बान्धवस्त्रियः मृदङ्गशङ्खभेर्यश्च वीणापणमगोमुखाः धुन्धुर्यानकघण्टाद्याने दुर्दुन्दुभयस्तथा प्रासादशिखरारूढाः पुरुनार्यो दिदृक्षया ववृषुः कुसुमैः कृष्णं प्रेमव्रीडा स्मितेक्षणाः सितातपत्रं जग्राह मुक्तादामि विभूषितं रत्नदण्डं गुडाकेशप्रियः प्रियतमस्यः उद्धवः सात्यकिश्चैव व्यजने परमाद्भुते विकीर्यमाणः कुसुमैरेजे मधुपतिः पथि अश्रूयन्ताशिषः सत्यास्तत्र तत्र द्विजेरिताः नानुरूपानुरूपाश्च निर्गुणस्य गुणात्मनः अन्योन्यमासीत् संजल्प उत्तम श्लोक चेतसां कौरवेन्द्र पुरस्त्रीणां सर्वश्रुति मनोहरः स वै किलायं पुरुषः पुरातनो य एक आसीद विशेष आत्मनि अग्रे गुणेभ्यो जगदात्मनीश्वरे निमीलितात्मन्निशि सुप्त शक्तिषु स एव भूयो निज वीर्य चोदितां स्वजीवमायां प्रकृतिं सिसृक्षतीम् अनाम रूपात्मनि रूपनामनि विधित् समानोऽनुससार शास्त्रकृत् स वा अयं यत्पदमत्र सूरजो जितेन्द्रिया निर्जितमातरिष्वनः पश्यन्ति भक्त्युत्कलितामलात्मना नन्वेष सत्वं परिमार्ष्टुमर्हति स वा अयं सख्यनुगीत सत्कथो वेदेषु गुह्येषु च गुह्यवादिभिः य एकैषो जगदात्मलीलया सृजत्यवत्यत्ति न तत्र सज्जते यदा ह्यधर्मेण तमो धियो नृपा जीवन्ति तत्रैष हि सत्वतः किल धत्ते भगं सत्यमृतं दयां यशो भवाय रूपाणि दधति युगे युगे अहम् अहो अलं श्लाघ्यतमं यदोः कुलम् अहो अलम पुण्यतमं मधोर्वनं यदेश
पुंसां वृषभश्रियः पतिः स्वजन्मना चंक्रमणेन चांचति अहो बत स्वर्ययशस्तिरस्करी कुशस्थली पुण्ययशस्करी भुवः पश्यन्ति नित्यं यदनुग्रहेषितं स्मितावलोकं स्वपतिं स्मयत् प्रजाः नूनं व्रतस्नानहुतादिनेश्वरः समर्चितो हि अस्य गृहीतपाणिभिः पिबन्ति याः सख्यधरामृतं मुहुर्व्रजस्त्रियः सम्मुहुर्यदाशयाः या वीर्यशुल्केन हृता स्वयंवरे प्रमथ्य चैद्य प्रमुखानि हि शुष्मिणः प्रद्युम्न सांबाम्बसुतादयो परा याश्चाहृता भौमवधे सहस्रशः एताः परं स्त्रीत्वमपास्तपेशलं निरस्तशौचं बत साधु कुर्वते यासां गृहात् पुष्करलोचनः पतिर्न जात्वपैत्या हृतिभिर्हृदि स्पृशन् एवं विधा गदन्तीनां सगिरः पुरयोषितां निरीक्षणेन भिनन्दन् सस्मितेन ययौ हरिः अजातशत्रुः कृतनां गोपीथाय मधुद्विषः परेभ्यः शङ्कितः स्नेहात् प्रायुङ्क्त चतुरङ्गिणीम् अथ दूरागतान् शौरिः कौरवान् विरहातुरान् सन्निवर्त्य दृढं स्निग्धान् प्रायात् स्वनगरीं प्रियैः कुरुजाङ्गल पाञ्चालान् शूरसेनान् सयामुनान् ब्रह्मावर्तं कुरुक्षेत्रं मत्स्यान् सारस्वतानथ मरुधल्वम् अतिक्रम्य सौवीरा वीरयोः परान् आनर्ता भार्गवोपागाक्षान्तबाहो मनाग्विभुः तत्र तत्रत्यैर्हरिः प्रत्युद्यतार्हणः सायं भेजे दिशं पश्चात् गविष्ठो गां गतस्तदा श्रीमद्भागवते महापुराणे पारमहंस्यां संहितायां श्रीकृष्ण शरणकमलार्पणमस्तु। कृष्णाय वासुदेवाय हरये परमात्मने प्रणतक्लेशनाशाय गोविन्दाय नमो नमः। सूत उवाच आनर्तान् सौपव्रज्य स्मृद्धान् जनपदान् स्वकान् दधमौ दरवरं तेषां विषादं शमयन्निव सौच्चकाशे धवलोदरो प्युरुक्रमस्याधरशोणशोणिमा दाध्यायमानः करकञ्जसम्पुटे यथाब्जखण्डे कलहंसौत्स्वनः तमुपश्रुत्य निनदं जगद्भयभयावहं प्रत्युद्ययुः प्रजाः सर्वा भर्तृदर्शनलालसाः तत्रोपनीतबलयोरवेर्दीपमिवादृताः आत्मा रामं पूर्णकामं निजलाभेन नित्यदा प्रीत्युत्फुल्लमुखाः प्रोचुर्हर्षगद्गदया गिरा पितरं सर्वसुहृदम् अवितारमिवार्भकाः नताः स्मतेनाथ सदाङ्घ्रिपङ्कजं विरिञ्च वैरिञ्च्य सुरेन्द्रवन्दितं परायणं क्षेममिहेच्छतां परं न यत्र कालः प्रभवेत् परः प्रभो भवायनस्त्वं भव विश्वभावना त्वमेव माताथ सुहृत्पतिः पिता त्वं सद्गुरुर्नः परमं च दैवतं यस्यानुवृत्त्या कृतिनो बभूमिम अहो सनाथा भवता स्म यद्वयं त्रैविष्टपानामपि दूरदर्शनं प्रेमस्मितस्निग्धनिरीक्षणाननं पश्येम रूपं तव सर्वसौभगं यर्ह्यम्बुजाक्षापससार भो भवान् कुरून्मधून् वाथ सुहृद्दृक्षया तत्राब्दकोटिप्रतिमः क्षणो भवेत् रविं विना क्ष्णोरिवनस्तवाच्युत इति चोदीरिता वाचः प्रजानां भक्तवत्सलः शृण्वानोऽनुग्रहं दृष्ट्या वितन्वन् प्राविशत्पुरीं मधुभोज दशार्हारः कुकुरान्धकवृष्णिभिः आत्मतुल्यबलैर्गुप्तां नागैर्भोगवतीमिव सर्वर्तु सर्वविभव पुण्यवृक्षलताश्रमैः उद्यानोपवनारामैर्भृतपद्माकरश्रियं गोपुरद्वारमार्गेषु घृतगौतुकतोरणां चित्रध्वजपताकाग्रैरन्तः प्रतिहता तपां सम्मार्जितमहामार्गरथ्यापणकचत्वरां सिक्तां गन्धजलैरुक्तां फलपुष्पाक्षताङ्कुरैः द्वारि द्वारि गृहाणां च दध्यक्षतफले
इक्षुभिः अलङ्कृतां पूर्णकुम्भैर्बलिभिर्धूपदीपकैः निशम्य प्रेष्ठमायां तं वसुदेवो महामनाः अक्रूरश्चोग्रसेनश्च रामश्चाद्भुतविक्रमः प्रद्युम्नश्चारुदेष्णश्च साम्बोजाम्बवती सुतः प्रहर्षवेगोच्छ्वसितशयनासनभोजनाः वारणेन्द्रं पुरस्कृत्य ब्राह्मणैः ससुमङ्गलैः शङ्खतूर्यनिनादेन ब्रह्मघोषेण चादृताः प्रत्युज्जग्मूरतैर्हृष्टा प्रणयागतसाध्वसाः वारमुख्याश्च शतशो यानैस्तद्दर्शनोत्सुकाः लसत्कुण्डलनिर्भात कपोलवदनश्रियः नटनर्तकगन्धर्वाः सूतमागधवन्दिनः गायन्ति चोत्तमश्लोक चरितान्यद्भुतानि च भगवांस्तत्र बन्धूनां पौराणामनुवर्तिनां यथा विद्युपसङ्गम्य सर्वेषां मानमादधे प्रभ्वाभिवादनाश्लेषकरस्पर्शस्मिते क्षणैः आश्वास्य चाश्वपाकेभ्यो वरैश्चाभिमतैर्विभुः स्वयं च गुरुभिर्विप्रैः सदारैस्तविरैरपि आशेभिर्युज्यमानोऽन्यैर्बन्दिभिश्चाविशत्पुरं राजमार्गं गते कृष्णे द्वारकायाः कुलस्त्रियः हर्म्याण्यारुर्विप्र तदेक्षणमहोत्सवाः नित्यं निरीक्षमाणानां यदपि द्वारकौकसां नैव तृप्यन्ते दृशश्रियो धामाङ्गमच्युतम् श्रियो निवासो यस्योरः पानपात्रं मुखं दृशां बाहवो लोकपालानां सारङ्गाणां पदाम्बुजं सितातपत्रव्यजनैरुपस्कृतः प्रसूनवर्षैरभिवर्षितः पथि पिशङ्गवासा वनमालया बभौ घनो यथार्कोडुपचापवैद्युतैः प्रविष्टस्तु गृहं पित्रो परिष्वक्तस्वमातृभिः ववन्दे शिरसा सप्तदेवकी प्रमुखा मुदा ताः पुत्रमङ्कमारोप्य स्नेहस्मितपयोधराः हर्षविह्वलितात्मानः शिशुर्नेत्रजैर्जलैः अथा विशत्स्वभवनं सर्वकामम् अनुत्तमं प्रासादायत्र पत्नीनां सहस्राणि च षोडश पत्न्यः पतिं प्रोष्य गृहानुपागतं विलोक्य सञ्जातमनो महोत्सवा उत्तस्थुरारात् सहसासनाशयात् साकं रतैर्व्रीडितलोचनानना तमात्मजैर्दृष्टिभिरन्तरात्मना दुरन्तभावा परिरेभिरे पतिं निरुद्धमप्यास्रवदम्बुनेत्रयोर्विलज्जतीनां भृगुवर्यवैक्लवात् यद्यप्यसौ पार्श्वगतो रहो गतस्तथापि तस्याङ्घ्रियुगं नवं नवं पदे पदे का विरमे तत्पदात् चलापि यच्छ्रीर्न जहाति कर्हिचित् एवं नृपाणां क्षितिभारजन्मनाम् अक्षौहिणीभिः परिवृत्ततेजसां विधाय वैरं श्वसनो यथानलं मिथो वधेनो परतो निरायुध स एष नरलोकेऽस्मिन्नवतीर्णः स्वमायया रेमे स्त्रीरत्नकूटस्थो भगवान् प्राकृतो यथा उद्दामभावपिशुनामलबल्गुहास व्रीडावलोकनिहतो मदनोऽपि यासां सम्मुह्य चापमजहात् प्रमदोत्तमास्ता यस्येन्द्रियं विमथितुं कुहकैर्न शेकुः तमयं मन्यते लोको ह्यसङ्गमपि सङ्गिनम् आत्मौपम्येन मनुजं व्याप्रणमानं यतो बुधः एतदीशनमीशस्य प्रकृतिस्थोऽपि तद्गुणैः न युज्यते सदात्मस्थैर्यथा बुद्धिस्तदाश्रया तं मे निरेबला मूढाः स्त्रैणं चानुव्रतं रहः अप्रमाणविदो भर्तुरीश्वरं मतयो यथा श्रीमद्भागवते महापुराणे पारमहंस्यां संहितायां श्रीकृष्णचरणकमलार्पणमस्तु। कृष्णाय वासुदेवाय हरये परमात्मने प्रणतक्लेशनाशाय गोविंदाय नमो नमः। अब इस अध्याय में परीक्षित महाराज का जन्म होगा। अभी तक भगवान वहीं इंद्रप्रस्थ में रह के द्रौपदी को उत्तरा के गर्भ की रक्षा की, कुंती को वरदान दिया विपदा सन्तु न शाश्वत, विपत्ति मांग ली कुंती। तो अब इस अध्याय में परीक्षित महाराज का जन्म। शौनक उवाच अश्वत्थाम्नोपसृष्टेन ब्रह्मशीर्ष्णोरुतेजसा
उत्तरायाः तो गर्भ ईशेना जीवितः पुनः तस्य जन्म महाबुद्धे कर्माणि च महात्मनः निधनं च यथैवासीत् सप्रेत्य गतवान् यथा तदिदं श्रोतुमिच्छामो गदितुं यदि मन्यसे ब्रूहि न श्रद्दधानानां यस्य ज्ञानमदाच्छुकः। सूत उवाच अपि पलद्धर्मराजः पितृवद्रञ्जयन् प्रजाः निःस्पृहः सर्वकामेभ्यः कृष्णपादाब्जसेवया सम्पदः क्रतवो लोका महिषी भ्रातरो महि जम्बूद्वीपाधिपत्यं च यशश्च त्रिदिवङ्गतं किं ते कामाः सुरास्पारः किं ते कामाः सुरस्पारः मुकुन्दमनसो द्विजाः अधिजर्रुर्मुदं राज्ञः क्षुधितस्य यथेतरे मातुर्गर्भगतो वीरः सतदा भृगुनन्दन ददर्श पुरुषं कञ्चित् दह्यमानोऽस्त्रतेजसा अङ्गुष्ठमात्रमवलं स्फुरत्पुरटमौलिनम् अपीच्य दर्शनं श्यामं तडिद्वाससमच्युतं श्रीमद्दीर्घचतुर्बाहुं तप्तकाञ्चनकुण्डलं क्षतजाक्षं गदापाणिम् आत्मनः सर्वतो दिशं परिभ्रमन्तमुल्काभां भ्रामयन्तं गदां मुहुः अस्त्रतेजस्वगदया निहारमिव गोपतिः विधमन्तं सन्निकर्षे पर्यैक्षतक इत्यसौ विधूय तदमे आत्मा भगवान् धर्मगुद्विभुः निशतो दशमासस्य तत्रैवान्तर्दधे हरिः ततः सर्वगुणोदर्के सानुकूलग्रहोदये जज्ञे वंशधरः पाण्डोर्भूयः पाण्डुरिवौजसा तस्य प्रीतमना राजा विप्रैर्धौम्यकृपादिभिः जातकं कारयामास वाचयित्वा च मङ्गलं हिरण्यं गां महीं ग्रामान् हस्त्यश्वान् नृपतिर्वरान् प्रादात् स्वन्नं च विप्रेभ्यः प्रजातीर्थे सतीर्थवित् तमोचुर्ब्राह्मणास्तुष्टा राजानं प्रश्रयान्वितम् एष ह्यस्मिन् प्रजातन्तौ पुरूणां पौरवर्षभ दैवेन प्रतिघातेन शुक्ले संस्थामुपेयुषि रातो वानुग्रहार्थाय विष्णुना प्रभविष्णुना तस्मान्नाम्ना विष्णुरात इति लोके बृहत्सभा भविष्यति न संदेहो महाभागवतो महान्। युधिष्ठिर उवाच अप्येष वंश्यान् राजर्षीन् पुण्यश्लोकान् महात्मनः अनुवर्तितास्विद् यशसा साधुवादेन सत्तमाः ब्राह्मणा ऊचुः पार्थ प्रजापिता साक्षात् इक्ष्वाकुरिव मानवः ब्रह्मण्यः सत्यसन्धश्च रामो दाशरथिर्यथा एष दाता शरण्यश्च यथा यौषी नरश्यभिः यशो वितनिता स्वानां दौष्यन्तिरिव यज्वनां धन्विनाम् अग्रणीरेष तुल्यश्च अर्जुनयोर्द्वयोः हुताशैव दुर्धर्षः समुद्रैव दुस्तरः मृगेन्द्रैव विक्रान्तो निषेव्यो हिमवानिव तितिक्षुर्वसुधेवासौ सहिष्णुः पितराविव पितामह समस्साम्ये प्रसादे गिरिशोपम आश्रयः सर्वभूतानां यथा देवो रमाश्रयः सर्वसद्गुणमाहात्म्ये एष कृष्णमनुव्रतः रन्तिदेवैवोदारो यजातिरिव धार्मिकः धृत्यावलिसमः कृष्णे प्रहरादैव सद्ग्रहः आहर्तैषेष्वमेधानां वृद्धानां पर्युपासकः राजर्षीणां जनयिता शास्ता चोत्पथगामिनां निग्रहीता कलेरेष भुवो धर्मस्य कारणात् तक्षकादात्मनो मृत्युं द्विजपुत्रोपसर्जितात् प्रपत्स्यतौपश्रुत्य मुक्तसङ्गः पदं हरेः जिज्ञास्ताद् मयाथात्म्यो मुनेर्व्याससुतादसौ हित्वेदं नृपगङ्गायां यास्यत्यन्धा कुतो भयम् इति राज्ञौपादिश्य विप्राजातककोविदाः लब्धा परितयः सर्वे प्रतिजग्मुस्वकान् गृहान् स एष लोके विख्यातः परीक्षिदिति यः प्रभुः गर्भे दृष्टमनुध्यायन् परीक्षेत नरेष्विह स राजपुत्रो वृधे आशु शुक्लैवोडुपः आपूर्यमाणः पितृभिः काष्ठाभिरिवसोन्वहं यक्षमाणोऽश्वमेधेन ज्ञातिद्रोहजिहासया राजा लब्धमनो दध्यावन्यत्र करदण्डयोः तदभिप्रेतमालक्ष्य भ्रातरोऽच्युतचोदिताः धनं प्रहीणमाजर्रुरुदीच्यां दिशि भूरिशः तेन संभृतसंभारो धर्मपुत्रो युधिष्ठिरः वाजिमेधैस्त्रिभिर्भीतो यज्ञैः समजयद्धरिम् आहूतो भगवान् राज्ञा याजयित्वा ऋग्विजय नृपम् उवास कतिचिन्मासान् सुहृदां प्रियकाम्यया ततो राज्ञाभ्यनुज्ञातः कृष्णया सह बन्धुभिः ययो द्वारवतीं ब्रह्मन् सार्जुनो यदुभिर्वृतः श्रीमद्भागवते महापुराणे पारमहंस्यां संहितायां श्रीकृष्णचरणकमलार्पणमस्तु। कृष्णाय वासुदेवाय हरये परमात्मने प्रणतक्लेशनाशाय गोविन्दाय नमो नमः। सूत उवाच
विदुरस्तीर्थयात्रायां मैत्रेयादात्मनोगतिं ज्ञात्वा गाद्धास्तिनपुरं तया वात्तविवित्सितः यावतः कृतवान् प्रश्नान् क्षत्ता कौशारवाग्रतः जातैकभक्तिर्गोविन्दे तेभ्यश्चोपररामः तं बन्धुमागतं दृष्ट्वा धर्मपुत्रः सहानुजः धृतराष्ट्रो ययुत्सश्च सूतः शारद्वतः पृथा गान्धारी द्रौपदी ब्रह्मन् सुभद्रा चोत्तरा कृपि अन्याश्च जामयः पाण्डोर्ज्ञातयः ससुता स्त्रियः प्रत्युज्जग्मुः प्रहर्षेण प्राणं तन्वैवागतम् अभिसङ्गम्य विधिवत् परिष्वङ्गाभिवादनैः मुमुचुः प्रेमबाष्पौघं विरहोत्कण्ठ्यकातराः राजा तमर्हयाञ्चक्रे कृतासन परिग्रहं तं भुक्तवन्तं विश्रान्तम् आसीनं सुखमासने प्रश्रयावनतो राजा प्राह तेषां च शृण्वतां युधिष्ठिर उवाच अपि स्मरथनो युष्मत्पक्षच्छाया समेधितान् विपद्गणाद्वशान्याग्नेर्मोचिता यत्समात्रिकाः कयावृत्त्या वर्तितं वश्चरद्भिक्षतिमण्डलं तीर्थानि क्षेत्रमुख्यानि सेवितानीह भूतले भवद्विधा भागवतास्तीर्थभूताः स्वयं विभो तीर्थी कुर्वन्ति तीर्थानि स्वान्तहस्थेन गदाभृता अपि नः सुहृदस्तात बान्धवा कृष्णदेवताः दृष्टा श्रुता वा यदव स्वपुर्यां सुखमासते इत्युक्तो धर्मराजेन सर्वं तत्समवर्णयत् यथानुभूतं क्रमशो विना यदुकुलक्षयं नर्मप्रियं दुर्विषं नृणां स्वयमुपस्थितं नावेदयत् स करुणो दुःखितान् द्रष्टुमक्षमः कञ्चित् कालमथावात्सीत् सत्कृतो देववत्सुखं भ्रातुर्ज्येष्ठस्य श्रेयस्कृत् सर्वेषां प्रीतिमावहन् अबिभ्रदर्यमादण्डं यथावदघकारिषु यावद्दधार शूद्रत्वं शापाद्वर्षशतं यमः युधिष्ठिरो लब्धराज्ञो दृष्ट्वा पौत्रं कुलन्धरं भ्रातृभिर्लोकपालाभैर्मुमुदे परयाश्रया एवं गृहेषु सक्तानां प्रमत्तानां तदीहया अत्यक्रामदविज्ञातः कालः परमदुस्तरः विदुरस्तदभिप्रेत्य धृतराष्ट्रम् अभाषत राजन्निर्गम्यतां शीघ्रं पश्येदं भयमागतं प्रतिक्रिया न यस्येह कुतश्चित् कर्हिचित् प्रभो स एव भगवान् कालः सर्वेषां नः समागतः येन चैवाभिपन्नोऽयं प्राणैः प्रियतमैरपि जनः सद्यो वियुज्येत किमुतान्यैर्धनादिभिः पितृभ्रातृसुहृत्पुत्रा हतास्ते विगतं वयः आत्मा च जरयाग्रस्तः परगेहमुपाससे अहो महीयसी जन्तोर्जीविताशायया भवान् धीमापवर्जितं पिण्डम् आदत्ते गृहपालवत् अग्निर्सृष्टो दत्तश्च गरोदाराश्च दूषिताः हृतं क्षेत्रं धनं येषां तद्दत्तैरसुभिः कियत् तस्यापि तव देहोऽयं कृपणस्य जिजीविषोः परैत्यनिश्चितो जीर्णो जरया वाससीव गतस्वार्थमिमं देहं विरक्तो मुक्तबन्धनः अविज्ञातगतिर्जह्यात् स वै धीर उदाहृतः यः स्वकात् परतो वेह जात निर्भेद आत्मवान् हृदि कृत्वा हरिं गेहात् प्रव्रजेत् स नरोत्तमः अथोदीचीं दिशं यातु स्वैरज्ञातगतिर्भवान् इतोर्वाक् प्रायशः कालः पुंसां गुणविकर्षणः एवं राजा विदुरेणानुजेन प्रज्ञाचक्षुर्बोधित आजमीढः छित्त्वा स्वेषु स्नेहपाशान्द्रढिम्नो निश्चक्राम भ्रातृसन्दर्शिताध्वा पतिं प्रयान्तं सुबलस्य पुत्री पतिव्रता चानुजगाम साध्वी हिमालयं न्यस्तदण्ड प्रहर्षं मनस्विनामिव सतसंप्रहारः अजातशत्रुः कृतमैत्रो हुताग्निर्विप्रान्नत्वातिलगो भूमिरुक्मैः गृहं प्रविष्टो गुरुवन्दनाय न चापश्यत् पितरौ सौबलीं च तत्र सञ्जयमासीनं पप्रच्छोद्विग्नमानसः गावल्गणेक्पनस्तातो वृद्धो हीनश्च नेत्रयोः अम्बा च हतपुत्रार्ता द्रिभ्यः क्व गता सुहृत् अपि मय्यकृतप्रज्ञे हतबन्धुस्तभार्यया आशंसमानः शमलं गङ्गायां दुःखितोपतत् पितर्युपरते पाण्डौ सर्वान्नः सुहृदशिशून् रक्षतां व्यसनतः पितृभ्यौ क्व गतावितः सूत उवाच कृपया स्नेहवैक्लव्यात् सूतो विरहकर्षितः आत्मेश्वरम् अचक्षाणो न प्रत्याहाति पीडितः विमृज्याश्रोणिपाणिभ्यां विष्टभ्यात्मानमात्मना अजातशत्रुं प्रत्यूचे प्रभो
गुरोः पादावनुस्मरन् संजय उवाच नाहं वेदव्यवसितं पित्रोर्वक्कुलनन्दन गान्धार्या वा महाबाहो मुषितोऽस्मि महात्मभिः अथा जगाम भगवान् नारदः सह तुम्बरुः प्रत्युत्थायाभिवाद्याः सानुजोऽभ्यर्चयन्निव युधिष्ठिर उवाच नाहं वेदगतिं पित्रोर्भगवन् क्व गतावितः अम्बा वा हतपुत्रार्ता क्व गता च तपस्विनी कर्णधारैवापारे भगवान् पारदर्शकः अथावभाषे भगवान् नारदो मुनिसत्तमः मा कंचन शुचो राजन् यदीश्वर वशं जगत् लोकाः सपालायस्येमे वहन्ति बलिमीषुतुः स संयुनक्ति भूतानि य एव वियुनक्ति च यथा गावो नसि प्रोतास्तन्त्यां बद्धा स्वधामभिः वाक्तन्यां नामभिर्बद्धा वहन्ति बलिमीषुतुः यथा क्रीडोपस्कराणां संयोगव्युमाभिः इच्छया क्रीडुस्यादां तथैवेषेच्छया नृणां यन्मन्यसे ध्रुवं लोकम् अध्रुवं वा न चोभयं सर्वथा न हि शोच्यास्ते स्नेहादन्यत्र मोहजात् तस्माज्जह्यङ्गवैक्लव्यम् अज्ञानकृतमात्मनः कथं त्वनादा कृपणा वर्तेरंस्ते च मां विना कालकर्मगुणाधीनो देहोऽयं पाञ्चभौतिकः कथम् अन्यांस्तु गोपायेत् सर्पग्रस्तो यथा परम् अहस्तानि सहस्तानाम् अपदानि चतुष्पदान् फल्गूनि तत्र महतां जीवो जीवस्य जीवनं तदिदं भगवान् राजन् एक आत्मात्मनां स्वदृक् अन्तरोऽनन्तरो भाति पश्यतं मायजोरुधा सोऽयमद्य महाराज भगवान् भूतभावनः कालरूपोऽवतीर्णोऽस्याम् अभावाय सुरद्विषां निष्पादितं देवकृत्यम् अवशेषं प्रतीक्षते तावद्भूयोऽयम् अवेक्षध्वं भवेद् यावदिहेश्वरः धृतराष्ट्रः सह भ्रात्रा गान्धार्या च स्वभार्यया दक्षिणेन हिमवत ऋषीणाम् आश्रमं गतः स्रोतोभिः सप्तभिर्या वै स्वर्धुनी सप्तधा व्यधात् सप्तानां प्रीतये नाना सप्तस्रोत प्रजक्षते स्नात्वानुसवनं तस्मिन् हुत्वा च अग्निन्यथा विधि अभक्षौपशान्तात्मा स आस्ते विगतैषणः जितासनो जितश्वासः प्रत्याहृतषड्रियः हरिभावनयाध्वस्तरजस्तत्त्वतमोमलः विज्ञानात्मनि संयोज्य क्षेत्रज्ञे प्रविलाप्यतं ब्रह्मण्यात्मानमाधारे घटाम्बरमिवाम्बरे ध्वस्तमाया गुणोदर्को निरुद्धकर्णाशयः निवर्तिताखिलाहार आस्ते स्थाणुरिवाचलः तस्यान्तरायो मयिवा भूः सन्न्यस्ताखिलकर्मणः स वा अद्यतनाद् राजन् परतः पञ्चमेहनि कलेवरं हास्यति स्वं तच्च भस्मी भविष्यति दह्यमाग्नेऽग्निभिर्देहे पत्युः पत्नी सहोटजे बहिस्थिता पतिं साध्वी तमग्निम् अनुवेक्ष्यति विदुरस्तु तदाश्चर्यं निशाम्य कुरुनन्दन हर्षशोकयुतस्तस्माद् गन्ता तीर्थनिषेवकः इत्युक्त्वाथारुहत् स्वर्गं नारदः सह तुम्बरुः युधिष्ठिरो वचस्तस्य हृदि कृत्वा जहाच्छुचः श्रीमद्भागवते महापुराणे पारमहंस्यां संहितायां श्रीकृष्णचरणकमलार्पणमस्तु। कृष्णाय वासुदेवाय हरये परमात्मने प्रणतक्लेशनाशाय गोविन्दाय नमो नमः। सूत उवाच संप्रस्थिते द्वारकायां जिष्णौ बन्धुदिदृक्षया ज्ञातुं च पुण्यश्लोकस्य कृष्णस्य च विचेष्टितं व्यतीताः कतिचिन्मासास्तदा नायात् ततोऽर्जुनः ददर्श घोररूपाणि निमित्तानि कुरुद्वः कालस्य जगतिं रौद्रां विपर्यस्तर्तु धर्मिणः पापीयसीं नृणां वार्तां क्रोधलोभान्वितात्मनां जिह्मप्रायं व्यवहृतं शाठ्यमिश्रं च सौहृदं पितृमातृसुहृद्भ्रातृदम्पतीनां च कल्कनं निमित्तान्यत्यरिष्टानि काले त्वनुगते नृणां लोभाद्य धर्मप्रकृतिं दृष्ट्वो वाचानुजं नृपः। युधिष्ठिर उवाच सम्प्रेषितो द्वारकायां जिष्णुर्बन्धुदिदृक्षया ज्ञातुं च पुण्यश्लोकस्य कृष्णस्य च विचेष्टितं गताः सप्ताधुना मासा भीमसेन तवानुजः नायाति कस्य वा हेतोर्नाहं वेदेदमञ्जसा अपि देवर्षिणा दृष्टः सकालोऽयमुपस्थितः यदात्मनोऽङ्गमात् क्रीडं भगवानुत्सुसृक्षति यस्मान्नः सम्पदो राज्यं दाराः प्राणाः कुलं प्रजाः
आसन सपत्न विजयो लोकाश्चेदनुग्रहात् पश्योत्पातान्नरव्याघ्रदिव्यान् भौमान् सदैहिकान् दारुणान् शंसतो दूरात् भयन्नो बुद्धिमोहनम् उर्वक्षिबाहवो मह्यं स्फुरन्त्यङ्ग पुनः पुनः वेपतुश्चापि हृदये आराद्दास्यन्ति विप्रियं शिवेशोद्यन्तमादित्यमभिरौत्य नलानना मामङ्गसारमे योऽयम् अभिरेभत्यभिरुवत् शस्ताः कुर्वन्ति मां सव्यं दक्षिणं पशवोपरे वाहांश्च पुरुषव्याघ्रलक्षये रुदतो मम मृत्युदूतः कपोतोऽयम् उलूकः कम्पयन्मनः प्रत्युलूकश्च कुह्वानैरनिद्रौ शून्यमिच्छतः धूम्रादिशपरिधयः कम्पते भूसहाद्रिभिः निर्घातश्च महांस्तादः साकं च स्तनयित्नुभिः वायुर्वातिखरस्पर्शो रजसा विसृजंस्तमः असृग्वर्षन्ति जलदा बीभत्समिव सर्वतः। कोनो बात अब तो ठीक हो गया है, कहा था कम ज्यादा करा देती अब कहा था क्या भैया अभी सूर्यं हतप्रभं पश्य ग्रहमर्धं मिथो दिवि ससङ्कुलैर्भूतगणैर्ज्वलिते इव रोदसी नद्यो नदाश्चक्षुभिता सरांसि च मनांसि च न ज्वलत्यग्निराज्ञेन कालोऽयं किं विधास्यति न पिबन्ति स्तनं वत्सा न दुह्यन्ति च मातरः उरुदन्त्यश्रुमुखा गावो न हृष्यन्ति शुभाव्रजे